sanctuary means abhayaranya means Sanskrit. Abhayaranyam abhayaranyam abhayaranye nasti bhayam abhayaranye ke santi simha vyagraha gajaha cho simha garjati vyagra garjati nardati gajaha uच्चैश्च नरदति गजः उच्चैश्च अभयारण्यम् अभयारण्यम् अभयारण्ये नास्ति भयम् अभयारण्ये के सन्ति वृकः शृगालः शल्यः च वृकः धावति शृगालः च धावति शल्यः वेगेन धावति शल्यः वेगेन अभयारण्यम् अभयारण्यम् अभयारण्ये नास्ति भयम् अभयारण्ये के सन्ति शशकः कपिः हरिणः च शशकः कूर्दति कपिः कूर्दति हरिणः उच्चैश्च कूर्दति हरिणः उच्चैश्च अभयारण्यम् अभयारण्यम् अभयारण्ये नास्ति भयम् अभयारण्ये के सन्ति करियादः वनमहिषः गिरिः करियादः निद्रां कुरुते वनमहिषः अपि निद्रां कुरुते गिरिः यटति सर्वत्र अभयारण्यम् अभयारण्यम् अभयारण्ये नास्ति भयम् अभयारण्ये के सन्ति खड्गी चित्रोष्टः भल्लूकः खड्गं मृगः तूष्णीं तिष्ठति चित्रोष्टः अपि तूष्णीं तिष्ठति भल्लूकः च उत्लवते अभयारण्यम् अभयारण्यम् अभयारण्ये नास्ति भयम्. Simha means lion, Vyagra means tiger, Gajaha means elephant, Vrukaha means wolf, Shrugalaha means fox, Shalya means porcupine, Shashaka means rabbit, Kapihi means monkey, Harin means deer, Karyadaha means hippopotamus. Then Vanamahisha means wild buffalo, Boar means Kirishi, Khadgi means rhinoceros, Chitroshta means giraffe, Ballukaha means bear. Thank you. Bye-bye.